गणपतये नमः। श्री शिव महापुराणे सप्तम्यां वायव्य संहितायाम् उत्तरभागे अथैकत्रिंशोऽध्यायः। उपमन्युरुवाच स्तोत्रं वक्ष्यामि ते कृष्ण पञ्चवरणमार्गतः योगेश्वरमिदं पुण्यं कर्म येन समाप्यते। जय जय जगदेकनाथ शम्भो प्रकृतिमनोहरा नित्यचितस्वभावा अतिगत कलुष प्रपञ्च वाचामपि मनसां पदवीमतीतत्वं स्वभावनिर्मला भोगा। जय सुन्दर चेष्टित स्वात्मतुल्य महाशक्ति जय शुद्ध गुणार्णव अनन्तकान्ति सम्पन्ना जया सदृश विग्रह अतर्क्य महिमाधरा जयानाङ्कुलमङ्गल निरञ्जन निराधारा जय निष्कारण उदया निरन्तर परानन्द जय निर्वृतिकारण जयाति परमेश्वर्य जयाति करुणास्पदा जय स्वतन्त्र सर्वस्व जया सदृश वैभव जयावृत महाविश्व जयानावृत केनचित् जयोत्तर समस्तस्य जयान्तर निरुत्तर जयाद्भुत जया शुद्र जय शत जया व्यय जयामेव जया माया जया भाव जयामला महाभुज महासारा महागुण महाकथा महाबल महामाया महारस महारता नमः परमदेवाय नमः परमहेतवे नमः शिवाय शान्ताय नमः शिवतराय ते त्वदीनमिदं कृतस्त्वं जगदीसुरसासुरम् अतस्त्वद्विहितामाज्ञां क्षमते कोते वर्तितुम् अयं पुनर्जनो नित्यं भवदेकसमाश्रयः भावानतोऽनुगृहास्मै प्रार्थितं सम्प्रयच्छतु। जयाम्बिके जगन्मातर जय सर्वजगन्मयी जया नवविधैकर्षे जयानुपमविग्रहे जय वाङ्मनसातीते जय चिद्वद्वान्भञ्जके जय जन्मजराहीने जया कालोत्तरोत्तरे जयानेकविधानस्ते जय विश्वेश्वर प्रिये जय विश्वसुराराध्ये जय विश्वविजृम्भिणी जय मंगल दिव्यांगी जय मंगल दीपिके जय मंगल चारित्रे जय मंगलदायिनी नमः परम कल्याण गुण संचय मूर्तये तत्वतः खलु समुत्पन्नं जगत्ययेव लीयते त्वद्वान् तत्फलं दातुमीश्वरोऽपि न शक्नुयात् जन्म प्रभृति देवेशि जनोऽयं त्वादुपाश्रितः अतोऽस्य तव भक्तस्य निर्वर्त्य मनोरथं पञ्चवक्त्रो दशभुजः शुद्धस्फटिकसन्निभः वर्णब्रह्म कलादेहो देवः सकलनिष्कलः शिवभक्तिसमारूढः शान्त्यतीतः सदाशिवः भक्त्या मयार्चितो मह्यं प्रार्थितं प्रयच्छतु सदाशिवाङ्गमारूढा शक्तिरिच्छया शिवाहया जननी सर्वलोकानां प्रयच्छतु मनोरथं शिवयोर्दयितौ पुत्रौ देव्यौ हिरम्भषण्मुखौ शिवानुभावौ सर्वज्ञौ शिवज्ञानामृताशिनौ तृप्तौ परस्परं स्निग्धौ शिवाभ्यां नित्यसत्कृतौ च सदा देवौ ब्रह्मदैस्त्रिदशैरपि
सर्वलोकपरित्राणां कर्तुमभ्युदितौ सदा स्वेच्छावतारं कुर्वन्तौ स्वांशभेदैर्नेशकः ताविमौ शिवयोपाशवे नित्यमित्थं मयार्चितौ तयोराज्ञं पुरस्कृत्य पार्थितं मे प्रयच्छतां शुद्धस्फटिकसङ्काशमीशाख्यं सदाशिवं मूर्धभीमानिनी मूर्तिः शिवस्य परमात्मनः शिवार्चनरतं शान्तं शान्त्यतीतं समास्थितं पञ्चाक्षरान्तिमं बीजं कलाभिः पञ्चभिर्युतं प्रथमावरणे पूर्वं शक्त्या सह समर्चितं पवित्रं परमं ब्रह्मा प्रार्थितं मे प्रयच्छतु बालसूर्यप्रतीकाशं पुरुषाख्यं पुरातनं पूर्ववक्त्राभिमानं च शिवस्य परमेष्टिनः शान्त्यात्मकं मरुत्संस्थं शम्भो प्रादर्शने रतं प्रथमं शिवबीजेषु कलासु च चतुष्कलम् पूर्वभागे मया भक्त्या शक्त्या सह समर्चितं पवित्रं परमं ब्रह्मा प्रार्थितं मे प्रयच्छतु अंचजननादिप्रतीकाशमघोरं घोरविग्रहं देवस्य दक्षिणं वक्त्रं देवदेवपदार्चकं विद्यापदं समारूढं वह्निमण्डलमध्यगं द्वितीयं शिवबीजेषु कलास्वष्टः कलान्वितं शम्भोर्दक्षिणदिग्भागे शक्त्या सह समर्चितं पवित्रं मध्यं ब्रह्मा प्रार्थितं ते प्रयच्छतु कुङ्कुमक्षोदसङ्काशं वामाख्यं वरवेशदृक्वस्त्रमुत्तरमीशस्य प्रतिष्ठायां प्रतिष्ठितं वारिमण्डलमध्यस्थं महादेवार्चनेरतं तुरीयं शिवबीजेषु त्रयोदशकलान्वितं देवस्योत्तरदिग्भागे शक्त्या सह समर्चितं पवित्रं परमं ब्रह्म पार्थितं ते प्रयच्छतु शङ्खकुन्देन्दुधवलं सद्याख्यं सौम्यलक्षणं शिवस्य पञ्चमं वक्त्रं शिवपादार्चनेरतं विवृत्तिपदनिष्ठं च पृथिव्यां समवस्थितं तृतीयं शिवबीजेषु कलाभिश्चाष्टभिर्युतं देवस्य पश्चिमे भागे शक्त्या सह समर्चितं पवित्रं परमं ब्रह्मा प्रार्थितं ते प्रयच्छतु शिवस्य च शिवायाश्च हन्मूर्ते शिवभाविते तयोराज्ञं पुरस्कृत्य ते मे कामं प्रयच्छतां शिवस्य च शिवायाश्च शिखामूर्ति शिवाश्रिते सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छतां शिवस्य च शिवायाश्च वर्मणा शिवभाविते सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छतां शिवस्य च शिवायाश्च नेत्रमूर्ति शिवाश्रिते सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छताम् अस्त्रमूर्ति च शिवयोर्नित्यमर्चनतत्परे सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छतां वामो ज्येष्ठस्तथा रुद्रः कालो विकरणस्तथा बलो विकरणश्चैव बलप्रथमनः परः सर्वभूतस्य दमनस्तादृशाष्टाश्च शक्तयः प्रार्थितं मे प्रयच्छन्तु शिवयोरेव शासनात् अथानन्तश्च सूक्ष्मश्च शिवश्चाप्येकनेत्रकः एकरुद्रस्त्रिमूर्तश्च श्रीकण्ठश्च शिखण्डकः तथाष्टौ शक्तयस्तेषां द्वितीयावरणेर्चिता ते मे कामं प्रयच्छन्तु शिवयोरेव शासनात् भवधामूर्तयाश्चष्टौ तासामपि च शक्तयः महादेवदयश्चान्ये
तथैकादशमूर्तयः शक्तिभिः सहिताः सर्वे तृतीयावरणे स्थिताः सत्कृत्य शिवयोराज्ञां दिशेतु फलमिस्पितं वृषराजो महातेजा महामेघसमन्वनः मेरुमन्दरकैलास हिमाद्रिशिखरोपमः सिताभ्रशिखराकारः ककुदा परिशोभितः महाभोगीन्द्रकल्पेन बालेन च विराजितः रक्तास्यः भृङ्गचरणो रक्तप्राय विलोचनः पीवरोन्नत सर्वाङ्गः सुचारुगमनोज्ज्वलः प्रशस्तलक्षणः श्रीमान् प्रज्वलन्मणिभूषणः शिवप्रियः शिवासक्तः शिवयोर्ध्वजवाहनः तथा तच्चरण्यास पावितापरविग्रहः गोराजपुरुषः श्रीमाश्चिमश्चूलवरायुधः तयोराज्ञां पुरस्कृत्य सा मे कामः प्रयच्छतु नन्दीश्वरो महातेज नागेन्द्रनयतात्मजा सनारायणैकदेवर्नित्यमभ्यर्च्य वन्दितः सर्वस्यान्तः पुरत्वारी सार्धं परिजनैः स्थितः सर्वेश्वर समप्रख्यः सर्वासुरविमर्दनः सर्वेषां शिवधर्माणां मध्यक्षत्वेऽभिषेचितः शिवप्रियः शिवासक्तः श्रीमच्छूलवरायुधः शिवाश्रितेषु संस्तत्वनुरक्तश्च तैरपि सत्कृत्यः शिवयोराज्ञां समे कामं प्रयच्छतु महाकालो महाबाहुर्महादेव इवापरः महादेवाश्रितानां तु नित्यमेवाभिरक्षतु शिवप्रियः शिवासक्तः शिवयोरर्चकः सदा सत्कृत्य शिवयोराज्ञां समे दिशतु काङ्क्षितं सर्वशास्त्रार्थतत्त्वज्ञः शास्ता विष्णोः परातनुः महामहोत्मतनयो मधुमासा सवप्रियः तयोराज्ञां पुरस्कृत्य समे कामं प्रयच्छतु ब्रह्माणि चैव माहेशी कौमारी वैष्णवी तदा वाराही चैव माहेन्द्री चामुण्डा चण्डविक्रमा एता वै मातरः सप्त सर्वलोकस्य मातरः प्रार्थितं मे प्रयच्छन्तु परमेश्वर शासनात् मत्मातङ्गवदनो गङ्गो माशशङ्करात्मजः आकाशदेहो दिग्बाहु सोमसूर्याग्निलोचनः ऐरावतादिभिर्दिव्यैर्दिग्गजैर्नित्यमर्चितः शिवज्ञानमदो भिन्न अस्त्रिदशानाम विघ्नकृत विघ्नकुञ्चासुरादीनां विघ्नेशः शिवभावितः सत्कृत्य शिवयोराज्ञां समे दिशतु काङ्क्षितं षण्मुखः शिवसम्भूतः शक्तिव्रजधरः प्रभु अग्नेश्च तनयो देवो अपर्णातनयः पुनः गङ्गायाश्च गणाम्बायाः कृतिकानां तथैव च विशाखेन च शाखेन नैगमेयेन चावृतः इन्द्रजीचन्द्रसेनानिस्तारकासुरजित्थता शैलानां मेरुमुख्यानां वेधकश्च स्वतेजसा तप्तचामीकरप्रख्या शतपत्रदलेक्षणः कुमारः सुकुमाराणां रूपोदाहरणं महत् शिवप्रिय शिवासक्तः शिवपादार्चकः सदा सत्कृत्य शिवयोराज्ञं समे दिशतु काङ्क्षितं ज्येष्ठवरिष्ठा वरदा शिवयोर्यजने रता तयोराज्ञां पुरस्कृत्य समे दिशतु काङ्क्षितं त्रैलोक्यवन्दिता साक्षदुल्काकारा गणाम्बिका
जगत्सृष्टि विवृद्ध्यर्थं ब्रह्मणभ्यर्थिता शिवा शिवायः प्रभिभक्ताय भ्रुवोरत्नरनिःसृता दाक्षायणी सती मेना ततः हैमावती उमा कौशिक्याश्च जननी भद्रकाल्यास्तथैव च अपर्णायाश्च जननी पाटलायास्तथैव च शिवार्चनरतां नित्यं रुद्राणी रुद्रवल्लभा सत्कृत्य शिवयो राज्ञां समे दिशतु काङ्क्षितं चण्डः सर्वगणेशानः शम्भोर्वदनसम्भवः सत्कृत्य शिवयो राज्ञां समे दिशतु काङ्क्षितं पिङ्गलो गणपः श्रीमाश्चिवात्सकः शिवप्रिय आज्ञया शिवयोरेव समे कामं प्रयच्छतु भृङ्गीषो नाम गणपः शिवाराधनतत्परः पृच्छतु समे कामं प्रत्युराज्ञा पुरःसरं वीरभद्रो महातेजा हिमकुन्देन्दुसन्निभः भद्रकाली प्रियो नित्यं मात्राणां चाभिरक्षिता यज्ञस्य च शिरोहर्ता दक्षस्य च दुरात्मनः उपेन्द्रेन्द्रियमादीनां देवानां मतङ्गतक्षकः शिवस्यानुचरः श्रीमाश्चिव शासनपालकः शिवयोः शासनदेव समे दिशतु काङ्क्षितं सरस्वती महेशस्य वाक्यसरोजसमुद्भवा शिवयोः पूजने सक्तः समे सा मे दिशतु काङ्क्षितं विष्णोर्वक्षः स्थिता लक्ष्मीः शिवयो पूजने रता शिवयो शासनादेव समे दिशतु काङ्क्षितं महामोटी महादेव्या पादपूजापरायणा तस्या एव नियोगेन समे दिशतु काङ्क्षितं कौशिकी सिंहमारूढा पार्वत्या परमासुता विष्णोर्निद्रा महामाया महामर्षिर्महामर्दिनी निशुम्भशुम्भसंहन्त्री मधुमासां सवप्रिया सत्कृत्य शासनं मातुः समे दिशतु काङ्क्षितं रुद्रसम्प्रख्याः प्रथमाः प्रथितैजसः भूताख्याश्च महावीर्या महादेव समप्रभाः नित्ययुक्ता निरूपमा निर्द्वन्द्वा निरुपप्लवाः सशक्त्यः सानुचराः सर्वलोकानमस्कृताः सर्वेषामेव लोकानां सृष्टिसंहरणक्षमाः परस्परानुरक्ताश्च परस्परमनुव्रताः परस्परमतिस्निग्धाः परस्पर नमस्कृताः शिवप्रियतमा नित्यं शिवलक्षणलक्षिता सौम्या घोरास्ततः मिश्राश्चान्तरालव्यात्मिका विरूपाश्च सुरूपाश्च नानारूपधरास्तथा सत्कृत्य शिवयोराज्ञां ते मे कामं दिशन्तु वै देव्याः प्रियसखीवर्गो देवीलक्षणलक्षिता सहितो रुद्रकन्याभिः शक्तिभिश्चाप्यनंशकः तृतीयावरणे शम्भोर्भक्त्या नित्यं समर्चितः सत्कृत्य शिवयोराज्ञां समे दिशतु मङ्गलं शिवाकरो महेशस्य मूर्तिर्दीप्तसुमङ्गलः निर्गुणो गुणसंकीर्णस्तथैव गुणकेवलः अविकारात्मकश्चाद्य एकः सामान्यविक्रियः असाधारणकर्मा च सृष्टिस्थितिलयक्रमात् एवं त्रिधा चतुर्ध्या च
विभक्तः पञ्चधा पुनः चतुर्थावरणे शम्भो पूजितानुगौ सः शिवप्रियः शिवासक्तः शिवपादार्चने रतः सत्कृत्य शिवयोराज्ञां समे दिशतु मङ्गलम् दिवाकर षडङ्गानि दीप्तिधाष्टाष्टशक्तयः आदित्यो भास्करो भानु रविश्चैत्यनुपूर्वशः अर्को ब्रह्मा तथा रुद्रो विष्णुश्चादित्यमूर्तयः विस्तरा सुतरा बोधिन्याप्यायिन्यपराः पुनः उषा प्रभा तथा प्राज्ञा सन्ध्या चेत्यपि शक्तयः सोमादिकेतुपर्यन्ताः गृहाश्च शिवभाविताः शिवयोराज्ञया नुन्ना मङ्गलं प्रदिशन्तु मे अथवा द्वादशादित्यास्तथा द्वादश शक्तयः ऋषयो देवगन्धर्वा पन्नगाप्सरसां गणाः ग्रामण्यश्च ततः यक्षा रक्षसाश्चासुरास्तथा सप्त गणाश्चैते सप्ताश्छन्दोमया हयाः वालखिल्यादयश्चैव सर्वे शिवपदार्चकाः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे ब्रह्माश्च देवदेवस्य मूर्तिभूमण्डलाधिपः चतुष्षष्टे गुणैश्वर्यो बुद्धितत्त्वे प्रतिष्ठितः निर्गुणो गुणसङ्कीर्ण अस्थैव गुणकेवलः अविकारात्मको देवस्ततः साधारणः पुरः असाधारणकर्मा च सृष्टिस्थिते लयक्रमात् एवं त्रिधा चतुर्धा च विभक्तः पञ्चधा पुनः चतुर्थावरणो शम्भो पूजितश्च सुहानुगः शिवप्रिया शिवासक्तः शिवपादार्चने रतः सत्कृत्य शिवयोराज्ञा समे दिशतु मङ्गलम् हिरण्यगर्भो लोकेशो विराटकालाश्च पुरुषः सनत्कुमारः सनकः सनन्दश्च सनातनः प्रजानां पतयश्चैव दक्षाद्या ब्रह्मसूनवः एकादश सपत्नीका धर्मः सङ्कल्प एव च शिवार्चनरताश्चैते शिवभक्तिपरायणः शिवज्ञावशगाः सर्वे दिशन्तु मम मङ्गलम् चत्वारश्च तथा देव सेतिहासपुराणकाः धर्मशास्त्राणि विद्याभिर्वैदिककिविः संमिताः परस्परविरुद्धार्था शिवप्रकृतिपारकाः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे अथ रुद्रौ महादेवः शम्भोर्मूर्तिर्गरीयसी वाह्निमण्डलाधीशः पौरुषैश्वर्यवान् प्रभु शिवाभिमानसम्पन्नौ निर्गुणास्त्रिगुणात्मकः केवलं सात्विकश्चापि राजश्चैव तामसः अविकारतः पूर्वं ततस्तु समवक्रयः असाधारणकर्मा च सृष्ट्याधिकरणात् पृथक् ब्रह्मणोऽपि शिरश्चेत्या जनकस्तस्य तत्सुतः जनकस्तनयश्चापि वृषणोरपि नयामकः बोधकश्च तयोर्नित्यम् अनुग्रहकरः प्रभु अण्डस्यान्तर्बहिर्वर्ती रुद्रो लोकद्वयाधिपः शिवप्रियः शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य समे दिशतु मङ्गलम्
तस्य ब्रह्मा षडङ्गानि विदेशान्त तथाष्टकम् तत्वारो मूर्तिभेदाश्च शिवपूर्वा शिवार्चकः शिवो भवो हरश्चैव मृडश्चैव तदा परा शिवस्याज्ञां पुरस्कृत्य मङ्गलं प्रदिशन्तु मे अथ विष्णुर्महेशस्य शिवस्यैव परा तनुः वारितत्त्वाधिपः साक्षात् व्यक्तपदसंस्थितः निर्गुणः सत्त्वबहुलस्थैव गुणकेवलः अविकाराभिमानी च त्रिसाधारणविक्रियः असाधारणकर्मा च षष्ठाधिकारणात् पृथक् दक्षिणाङ्गभवेनापि स्पर्धमानः स्वयंभुवा आज्ञेन ब्रह्मणा साक्षात् सृष्टः स्रष्टा च तस्ततु अण्डस्यान्तर्बहिर्वर्ती विष्णुर्लोकः द्वयापिदः असुरान्तकरश्चाक्री शक्रस्यापि तथानुजः प्रादुर्भूतश्च दशधा भृगुशापपच्छलादिह भूभारनिग्रहार्थाय स्वेच्छयावताररक्षितौ अप्रमेयबलो मायया मोहयज्जग मूर्तिं कृत्वा महाविष्णु सदा विष्णुमथापि वा वैष्णवै पूजितौ नित्यं मूर्तित्रयमात्रमयासने शिवप्रियः शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य समे दिशतु मङ्गलं वासुदेव निरुद्यश्च प्रद्मुनश्च ततः परः संकर्षणः समाख्यातस्तस्रो मूर्त्यो हरे मत्स्यः कूर्मो वराहश्च नारसिंहोऽथ वामनः रामत्रयं तथा कृष्णो विष्णुस्तुरगवक्त्रकः चक्रं नारायणस्यास्त्रं पाञ्चजन्यं च शार्ङ्गकम् सत्कृत्य शिवयोराज्ञं मङ्गलं प्रदिशन्तु मे प्रभा सरस्वती गौरी लक्ष्मीश्च शिवभाविता शिवयोः शासनादेता मङ्गलं प्रदिशन्तु मे इन्द्रौ अग्निश्च यमश्चैव निर्त्रिवरुणस्तथा वायु सोमः कुबेरश्च तथीशानस्त्रिशूलदृक् सर्वे शिवार्चनरताः शिवस्भावः भाविताः सत्कृत्य शिवयोराज्ञां मङ्गलं प्रदिशन्तु मे त्रिशूलमथ वज्रं च ततः परशुसायकौ सङ्गपाशाङ्कुशाश्चैव पिनाकाश्च युधोत्तमः दिव्यायुधानि देवस्य देव्याश्चैतानि नित्ययशः सत्कृत्य शिवयोराज्ञं रक्षां कर्वन्तु मे सदा वृषरूपधरो देवः सौरभेय महाबला वद्वाख्या अनलस्पर्धी पञ्चगोमात्रभिर्वृतः वाहनत्वामनुप्राप्तस्तपसा परमेशयो तयोराज्ञं पुरस्कृत्य समे कामं प्रयच्छतु नन्दासुनन्दासुरभिः सुशीला सुमनास्तथा पञ्चगोमातरस्त्वेता शिवलोके व्यवस्थिताः शिवभक्तिपरा नित्यं शिवार्चनपरायणः शिवयो शासनादेव दिशन्तु मम वाञ्छितं क्षेत्रपालो महातेजा नीलजीमूतसन्निभः द्राष्टाकरालवदनः स्फुरद्रक्ताधरोज्ज्वलः रक्तोर्ध्वमूर्तिः
ध्वजः श्रीमान् भ्रुकुटिलेक्षणः रक्तवृत्तत्रिनयनः शशिपन्नगभूषणः नत्नस्त्रिशूलपाशासि कपालो धतपार्णिकः भैरवो भैरवै सिद्धैर्योगिनीभिश्च संवृतः क्षेत्रे क्षेत्रे समासीनः स्थितौ यो रक्षकः सतां शिव प्रणाम परमः शिवसद्भावभावितः शिवाश्रितान् विशेषेण रक्षन्पुत्रा निवौरसां सत्कृत्यः शिवयोराज्ञां समे दिशतु मङ्गलम् तालजङ्घादयस्तस्य प्रथमावरणोर्चिताः सत्कृत्य शिवयोराज्ञां चत्वारः समवन्तु मां भैरवाद्याश्च ये चान्ये समन्तातस्य वेष्टिताः तेऽपि मामनुग्रहन्ति शिवशासन गौरवात् नारदाश्च मुनौ दिव्या देवैश्च पूजिताः साध्या नागश्च ये देवा जनलोकनिवासिनः विनिवृत्ताधिकाराश्च महर्लोकनिवासिनः सप्तर्षयस्तथान्ये वैमानिकगणैः सह सर्वे शिवार्चनरताः शिवाज्ञावशवर्णितः शिवयोराज्ञमहं दिशन्तु मम काङ्क्षितं गन्धर्वाद्याः पिशाचान्ताश्च तस्रो देवयोनयः सिद्धा विद्याधराद्याश्च येऽपि चान्ये नभश्चराः असुरा राक्षसाश्चैव पातालवासिनः अनन्ताद्याश्च नागेन्द्र वैनतेयादयो द्विजाः कूष्माण्डः प्रेतवेताला ग्रहभूतगणापरे ढाकनिश्चापि योगिन्या शाकिन्यश्चापि तादृशः क्षेत्रराम गृहादीनि तीर्थन्या यतनानि च द्वीपा समुद्रा नद्यश्च नदाश्चान्ये सरांसि च गिरयश्च सुमेर्वाद्य काननानि समन्ततः पशवः पक्षिणो वृक्षः कृमिकीटकदयो मृगाः भुवनान्यपि सर्वाणि भुवनानामधीश्वराः अण्डान्यावरणै सार्धमाशाश्च दश दिग्गजाः वर्णपदानि मन्त्राश्च त्वत्वान्यपि महाधिपौ ब्रह्माण्डधारका रुद्राश्चान्ये सशक्तिकाः यच्च किञ्चिज्जगत्यस्मिन्नदृष्टं चानुमितं श्रुतं सर्वे कामं प्रयच्छन्तु शिवयोरेव शासनात् अथ विद्या पराशैवी पशुपाशनविमोचिनी पञ्चार्थ संचिता दिव्या पशुविद्या बहिष्कृता शास्त्रं च शिवधर्माख्यं धर्माख्यं च तदुत्तरं शैवाख्यं शिवधर्माख्यं पुराणं श्रुतिसम्मतं शैवागमनाश्च ये चान्ये
कामिकाद्याश्चतुर्विधा शिवाभ्यां विशेषेण सत्कृत्येह समर्चिता ताभ्यामेव समाज्ञाता ममाभिप्रेतसिद्धये कर्मेदमनुमन्यान्ताः सफलं साध्यनुष्ठितं श्वेताद्य नकुलीशान्तां शिवस्याश्चापि देशिकाः तत्सन्ततीय गुरवो विशेषाद् गुरवो मम शैव महेश्वरश्चैव ज्ञानकर्मपरायणा कर्मेदमनुमन्यान्तां सफलं साध्यनुष्ठितं लौकिका ब्राह्मणा सर्वे क्षत्रियाश्च शिवक्रमात् वेदाङ्गतत्त्वज्ञाः सर्वशास्त्रविशारदाः सांख्या वैशेषिकाश्चैव योगा नैयायिका नराः सौरा ब्रह्मास्तथा रौद्र वैष्णवाश्चापरे नराः शिष्टाः सर्वे विशिष्टश्च शिवशासनयन्त्रिताः कर्मेदमनुमन्यान्तां ममाभिप्रेतसाधकं शैवाः सिद्धान्तमार्गस्था शैवाः पशुपथास्तथा शैवा महाव्रतधरा शैवाः कपालिकाः परे शिवाज्ञापालका पूज्या ममापि शिवशासनात् सर्वे मामनुगृहन्तु शंसन्तु सफलक्रियां दक्षिणज्ञाननिष्ठाश्च दक्षिणोत्तरमार्गगाः अविरोधेन वर्तन्तां मन्त्रत्रयोर्थिनो मम नास्तिकाश्च शटाश्चैव कृतघ्नाश्चैव तामसाः पाषाण्डश्चातिपापाश्च वर्तन्तां दूरते मम बहुभिः किं स्तुतितैरस्त्र येऽपि केऽपि चिदास्तिकाः सर्वे मामनुगृहन्तु सन्तः शंसन्तु मङ्गलम् नमः शिवाय साम्बाय ससुतायादिहेतवे पञ्चवर्णरूपेण प्रपञ्चेनावृतायते इत्युक्त्वा दण्डवमुभूमि प्रणिपत्य शिवां जपेत् पञ्चाक्षरीं विद्यामष्टोत्तरशतावरां तथैव शक्तिविद्यां च जपित्वा तत्समर्पणं कृत्वा त्वं क्षमियतवेषं पूजाशेतं समाप्येत एतत्पुण्यतमं स्तोत्रं शिवयोर्हृदयङ्गमं सर्वाभीष्टप्रदं साक्षात् भुक्तिमुक्तैकसाधनं य इदं कीर्तये नित्यं शृणुपाद्वा समाहितः स विदुयाशु पापानि शिवसायुज्यमाप्नुयात् गोघ्नश्चैव कृतघ्नश्च वीरः भ्रूणापि वा शरणागतधाती च मित्रविश्रमघातकः दुष्टपापा समाचारो मातृहा पितृहापि वा
स्तवेनानेन जप्तेन तत्त्वपापात् प्रमुच्यते। दुःस्वप्नाधिमहानर्थ सूचकेषु भयेषु च यदि संकीर्तयेदेतन् ततो नार्थभाग् भवेत्। आयुरारोग्यमैश्वर्यं याचन् यदपि वाञ्छितं स्तोत्रस्यास्य जपे तिष्ठस् तत्सर्वं लभते नरः। असम्पूज्य शिवस्तोत्रं जपात् फलमुदाहतं सम्पूज्य च जपे तस्य फले वक्तुं च शक्यते। आस्थामेयं फलावाप्तिरस्मिन् संकीर्तिते सति सार्धाम्बिकायाः देवः श्रुत्वैवं दिवि तिष्ठति। तस्मान्भसि सम्पूज्य देवदेवं स होमया कृताञ्जलिपुटास्तिष्ठन् स्तोत्रमेतदुदीरयेत्। इति श्री शिवमहापुराणे सप्तम्यां वायव्यसंहिताम् उत्तरभागे शिवमहास्तोत्रवर्णनं नाम 31 ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय।